अर्जुनवाचो एवं सकलयुक्ताये भक्ताः सम्परिपासते ये चाप्यचर्मव्यक्तं तेषां के योगवित्तमः। श्रीभगवानुवाच मय्यावेश्य मनो ये मां नित्ययुक्ता उपासते श्रद्धया परयोगेता ते मे युक्ततमा मतः। ये व्यक्तं पर्युपासते सर्वत्र गतिं च कूटस्थ ध्रुवम् सर्वेन्द्रियग्रामः सर्वत्र समबुद्धया ते प्राणिवन्ति मामेव सर्वभूतैते रताः। क्लेशोदितरस्तेषाम् अव्यक्तायचेतसाम् अवेत्तायगतिर्दुःखं देहवरीर्भासते ये तु सर्वाणि कर्माणि मयि सन्न्यस्यमत्पराः अनन्येनयोगेन माम् उपासते तेषामहमसमुद्धर्ता मृत्युसंसारसागरः। भवानी नाचिरा पार्थ मय्यावेशितचेतसाम् मय्येव मनः मय्येव बुद्धिं निवेशय निवसस्व मय्येव मत ऊर्ध्वं न संशयः। अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासेन ततो मामिच्छातुं धनञ्जय अभ्यासेन कर्तोषि मत्कर्म परमो भव मदनकर्माणि पूर्वं सिद्धिमवाप्स्यसि अतएतत्त्वसन्तोषे कर्तुं नात्योगमाश्रितः सर्वकर्मफलत्यागः तथा गुरुर्यथात्मः श्रेयो हि ज्ञानाभ्यासः ज्ञानं ध्यानाभिषिच्यते ध्यानात् कर्मफलत्यागः त्यागः गतिचिन्तनम् अवेष्टा सर्वभूतानां मैत्रा करुण एव च निर्ममो निरहङ्कारः समादुःखं गच्छति सन्तुष्टः सततं योगी यथात्मा